साम्राट् अशोकः पितुः बिन्दुसारस्य मरणस्य वार्तां श्रुत्वा उज्जयिनीतः स्वल्पेन सैन्येन सह पाटलीपुत्रं गत्वा आत्मानं मारयितुम् उद्युक्तां राजकुमारां संहृत्य अग्रे गतवान् अशोकः। पितुः अन्त्यसंस्कारस्य अनन्तरं ज्येष्ठानाम् अपेक्षानुसारं राज्यभारं स्वीकृतवान् सः। तक्षशिलातः क्रोधाविष्टः सन् आगतः सुषेणः स्वस्य दुरहङ्कारस्य कारणेन राजधान्याः प्रवेशसमये एव मारितः अभवत्। विदिशादेव्याः अनुमतिं प्राप्य ज्येष्ठानाम् अपेक्षानुसारम् अन्यां राजकुमारीम् ऊढ्वा अशोकः पट्टाभिषक्तः अभवत्। केषाञ्चित् दिनानाम् अनन्तरं मन्त्रिणः सेनाधिपतेः च वचनस्य प्रेरणया कलिङ्गदेशस्य उपरि आक्रमणं कर्तुं पाटलीपुत्रे युद्धसिद्धाः आरब्धाः। तदनन्तरं पाटलीपुत्रतः उज्जयिनीं गतः वार्तावाहकः दूतः प्रासादं गत्वा विदिशादेव्या मिलित्वा महाराज्ञै नमः इति वदन् आदरेण शिरः अवनमय्य नमस्कृतवान्। भोः, अधुना महाराज्ञे इति मम सम्बोधनं न करणीयम्। अशोकस्य नूतना वधूः सन्धिमित्रा एव तादृशं सम्बोधनम् अर्हति। अतः भवान् मया सह सहजतया एव व्यवहरतु। मम तु तद्विषये खेदः नास्ति इति उक्तवती विदिशा। देवी, क्षन्तव्यः अहम्। महाराजः द्वितीयविवाहं कृतवान् इति कारणेन एव भवती महाराज्ञी न इति वक्तुं न शक्यते। भवतीं भवत्याः अपत्यानि च महाराजः सर्वदा स्मरति। द्विवारं स्वस्य प्राणान् रक्षितवतीं भवतीं महाराजः कथं वा विस्मर्तुं शक्नोति। भवत्याः पुत्रयोः च दर्शनेन बहु उत्सुकः अस्ति महाराजः। अचिरात् एव सः कलिङ्गस्य उपरि आक्रमणं कर्तुं प्रस्थास्यते। अतिसमर्थः अपि वीरः युद्धे किं भवति इति पूर्वमेव ऊहितुं न शक्नोति खलु। अतः ततः पूर्वं सुरक्षतादृष्ट्या भवती पुत्रौ च पाटलीपुत्रे स्थापनीयाः इति महाराजः इच्छति इति वदन् सः दूतः अशोकेन दत्तं पत्रं तस्यै समर्पितवान्। तस्य वचनस्य श्रवणेन विदिशायाः शान्तं मनः दुःखेन आवृतम् अभवत्। तस्याः मुखं दुःखेन म्लानं जातम्। दूतेन दत्तं पत्रं सा सावधानं पठितवती। पश्चात् तस्याः दृष्टिः किञ्चित् कालं यावत् दूरे एकस्य वृक्षस्य अधः उपविश्य प्रसन्नतया ताडग्रन्थानाम् अध्ययने निरतयोः पुत्रयोः निक्षिप्ता अभवत्। पश्चात् सा स्वदृष्टिं प्रतिहरन्ती दूरं प्रति, भोः, विक्षुब्धे अस्मिन् नगरे शान्तिं पुनः प्रतिष्ठापितवान् अस्ति मम पतिः। तदर्थं कियन्तं परिश्रमं कृतवान् सः इति अहं जानामि एव। सः बहु जागरूकतया धर्मविरुद्धान् नियमान् कृत्वा तेषां नियमानाम् अन्वयनार्थं प्रामाणिकान् समर्थान् अधिकारिणः नियुक्तवान् आसीत्। अधिकारिणः समर्थाः सन्ति इत्येव अस्मिन् प्रदेशे अधुना जनाः मम पुत्रौ च सुखेन जीवन्तः सन्ति। सहजतया शान्ते अस्मिन् परिसरे उत्तमानां गुरूणां मार्गदर्शेन महेन्द्रः सङ्घमित्राच्च सम्यक् अध्ययनं कुर्वन्तौ स्तः। रागद्वेषाणां स्थानभूतां सद्यः काले एव रक्तसिक्तां राजधानीं प्रति मुग्धयोः सुन्दरयोः बालयोः नयनं किं युक्तं भवेत्। न केवलं तावत्, मम पूज्यः गुरुः उपगुप्तवर्यः तदा तदा उज्जयिनीम् आगच्छति। तं द्रष्टुं तस्य सेवां कर्तुं च मम पुत्रौ बहु इच्छतः। तादृशः विरलः अवकाशः पाटलीपुत्रे न लभ्यते खलु। अधिकारार्थं पदव्यर्थं च
कलहं कुर्वद्भ्यः ऋते अन्येषां केषां वा सहवासः मम बालयोः लभ्येत तत्र इति उक्तवती चिन्ताक्रान्ता सती। एतत् श्रुत्वा दूतः मौनं स्थितवान्, किमपि न उक्तवान्। भोः, राज्ञः विषये मम महान् अभिमानः आदरः च अस्ति, परन्तु तस्य एषा चैत्रयात्रा मह्यं किञ्चिदपि न रोचते। मुग्धजनानां क्रूरतया मारणात् शान्तस्य समुग्धस्य नगरस्य श्मशानरूपेण परिवर्तनात् च ऋते किम् अन्यत् प्रयोजनम् अस्ति चैत्रयात्रातः? एतादृशं क्रौर्यं हिंसा चापि महाराजस्य अशोकस्य नाम्ना प्रचलति खलु इति एव मम अधिकं दुःखम्। युद्धे यासां पतयः, पुत्राः, सहोदराः, पितरः इत्यादयः मृताः भवेयुः, तासां महिलानां हृदयविद्रावकं रोदनं कीदृशं स्यात् इति कल्पनेन एव मम हृदयं कम्पते। युद्धे हस्तपादस्य नाशेन तादृशं कृत्यं कृतवतः शापतः ये सैनिकाः प्राणान् त्यजेयुः, तान् विस्मर्तुं कथं वा शक्नुमः? एवं युद्धेन सर्वेषामपि हानिः एव, लाभः कस्यापि नास्ति। अतः यदि युद्धस्य संकल्पं महाराजः परित्यजेत् तर्हि अहं राजधानीं प्रति आगच्छेयम्। एतं विषयं महाराजं भवान् वदतु इति गम्भीरतया उक्तवती विदिशा। महाराज्ञी, करुणापूर्णस्य भवत्याः निवेदनस्य उत्तरं दातुं महाराजस्य अधुना समयः नास्ति इति अहं चिन्तयामि, यतः अधुना एव जैत्रयात्रार्थं सर्वाः सिद्धताः त्वरया प्रचलन्त्यः सन्ति। प्रायः जैत्रयात्रां प्रति गमनात् पूर्वम् एकवारं भवती पुत्रौ च द्रष्टव्याः इति महाराजस्य इच्छा स्यात् इति विनयेन उक्तवान् दूतः। तच्छक्येत इति मम अपि निरीक्षा नास्ति। अतः इतः एव महाराजस्य शुभम् आशंसामि। अत्रैव समीपस्थायां गुहायाम् उपविश्य तस्य निमित्तं प्रार्थनां करोमि। किन्तु मम प्रार्थना महाराजः युद्धे जयं प्राप्नोतु इति न, अपि तु तस्मिन् विवेकोदयः भवतु, तस्मिन् ज्ञानस्य वर्धनं भवतु इति। तेन तस्मिन् शान्तभावः उत्पन्नः भवतु इति च। भवान् एतावद्दूरम् आगमनस्य कष्टम् ऊढवान् अस्ति, तदर्थम् अहं भवद्विषये कृतज्ञा अस्मि इति उक्तवती। दूतः तां पुनः नमस्कृत्य ततः प्रस्थितवान्। अशोकः कदाचित् सायंकाले प्रशान्तसमये प्रासादस्य उपरि अस्तं गच्छन्तं सूर्यं पश्यन् उद्विग्नः सन् अटन् आसीत्। तदा यशः तत्र आगत्य अशोकं नमस्कृतवान्, किन्तु अशोकः तं किमपि न उक्तवान्। तदा यशः, महाराज, किमर्थम् एतादृशं मौनम् इति तं पृष्टवान्। तस्य उत्तररूपेण दीर्घं निःश्वसन्, सद्यः एव मया अशुभवार्ताद्वयं श्रोतव्यम् अभवत् इति उक्तवान् अशोकः व्याकुलतया। किं तत् इति आश्चर्येण पृष्टवान् यशः। कलिङ्गतः अस्माकं गुप्तचरैः आनीता अस्ति प्रथमा अशुभवार्ता। तत्र राज्ञः उत्तराधिकारी मृतः अस्ति इति तु सत्यमेव, तथापि तत्र शक्तिः क्षीणा अस्ति इति तु मिथ्या। कलिङ्गस्य 24 विभागानाम् अधिकारिणः अपि सङ्घटिताः सन्तः एकस्य शासने यादृशी दक्षता स्यात् तादृश्या दक्षता शासनं कुर्वन्तः सन्ति। तेषाम् ऐकमत्यम् अभेद्यम् अस्ति। अपि च विशेषप्रशिक्षणेन युक्तं तेषां सैन्यं बहु समर्थम् अस्ति इति श्रूयते। वाणिज्ये अपि अधुना राज्ञः मरणानन्तरमपि वर्धनम् एव दृश्यमानम् अस्ति, न तु क्षीणता इत्यपि ज्ञायते इति उक्तवान् अशोकः कोपेन। भवतु नाम, द्वितीया अशुभवार्ता का इति पृष्टवान् यशः। भवतः प्रियभगिनी विदिशा पुत्रौ अत्रैव सुखेन भवतः इति कारणम् उक्त्वा
पाटलीपुत्रं प्रति आगमनं निराकृतवती अस्ति इति उक्तवान् अशोकः। महाराज, तया दत्तं कारणं तु योग्यमेव अस्ति खलु, यतः बालौ वस्तुतः तत्र सन्तोषेण स्तः इति भवान् अपि जानाति। यत्र शान्तिः तृप्तिः च अस्ति तत् स्वर्गतुल्यं भासते एव खलु इति वदन् यशः मध्ये स्वस्य वचनं किञ्चित् कालं यावत् स्थगयित्वा पुनः शान्ततया उक्तवान्, महाराज, भवान् अशुभवार्ताद्वयं श्रावितवान्। अहं तृतीयाम् अशुभवार्तां वक्तुकामः अस्मि। तदर्थम् आदौ एव भवतः क्षमां प्रार्थये इति। का सा दुर्वार्ता इति भावेन यशं दृष्टवान् अशोकः। अस्माकं वाणिज्यनौकाः विविधानि वस्तूनि स्वीकृत्य वाणिज्यार्थं सुवर्णद्वीपान् प्रति गतवत्यः आसन् इति भवान् जानाति एव। किन्तु जावा, सुमात्रा, बाली इत्यादिषु द्वीपेषु अस्माकं वणिजः एकमपि वस्तु विक्रेतुम् अशक्ताः जाताः सन्ति। तत्रत्याः कलिङ्गदेशात् ऋते अन्येभ्यः वस्तूनि क्रेतुं न इच्छन्ति। तैः सह प्राचीनकालतः कलिङ्गस्य वाणिज्याम् उत्तमः सम्बन्धः अस्ति इति श्रूयते इति उक्तवान् यशः। सः सम्बन्धः नष्टः यथा स्यात् तथा अस्माभिः करणीयम्। सद्यः एव कलिङ्गस्य उपरि आक्रमणं करिष्यामः एव। तस्य स्वायत्तीकरणस्य अनन्तरम् अस्माकम् अनुमतिः अस्ति चेदेव कलिङ्गस्य वणिजः तैः द्वीपजनैः सह वाणिज्यम् अनुवर्तयितुम् अर्हन्ति। सर्वाः समस्याः मम जैत्रयात्रायाः सङ्कल्पं दृढयन्त्यः सन्ति। अतः उत्तमाः सज्जताः क्रियन्ताम् इति आदिष्टवान् अशोकः कोपेन। अशोकः स्वस्य वेदनां निराशां च गोपयितुं तथा आवेशेन वदन् अस्ति इति यशः ज्ञातवान्। किन्तु अशोकं प्रति किमपि वक्तुम् अशक्तः सः मौनम् आश्रितवान्। दयानद्याः तीरे विराजमाना अस्ति सुन्दरी नगरी तोशाली। नगरस्य सीमायाम् एव लघुपर्वताः, सुन्दराणि उद्यानि च सन्ति। पुराणकालतः सरस्वती इति नाम्ना प्रसिद्धा नदी एव दयानदी। पूर्वं सरस्वतीनद्याः तीरे दधीचिः नाम ऋषिः वसति स्म। तदा वृत्रः नाम राक्षसः बलिष्ठः सन् मनुष्यान् देवताः च बहुधा पीडयन् आसीत्। ऋषीणां मुनीनां च यागादिषु सः बहुधा विघ्नं जनयति स्म। तं मारयितुम् इन्द्रः अपि समर्थः न अभवत्। तपोनिधेः ऋषेः दधीचेः अस्तिभिः रचितेन वज्रायुधेन एव वृत्रासुरस्य मरणं भविष्यति इति ध्यानसमये ज्ञात्वा इन्द्रः तं विषयं दधीचिम् उक्तवान्। अस्थीनि दातव्यानि इति प्रार्थितवान् च। जनसेवां जनार्दनसेवां मन्यमानः दधीचिः इन्द्रस्य प्रार्थनां पुरस्कुर्वन् ध्याननिरतः सन् योगमार्गेण शरीरं त्यक्तवान्। अनन्तरं दधीचेः कशेरुं स्वीकृत्य वज्रायुधं कृतवान् इन्द्रः। ऋषेः तपोबलेन युक्तैः अस्तिभिः निर्मितेन वज्रायुधेन वृत्रः हतः। तेन मनुष्याणां, देवानां, ऋषिमुनीनां च कष्टानां निवारणम् अभवत्। दधीचेः त्यागगुणः, तस्य पवित्रं स्मरणं च तोषाल्याः प्रजाः आदर्शपुरुषान् करोति स्म। अन्येषां साहाय्यं कर्तुं ते सर्वदा बद्धकटयः भवन्ति स्म। यद्यपि तत्र ब्राह्मणाः अधिकाः आसन् तथापि ते अल्पसङ्ख्याकान् बौद्धान् जैनान् च आदरेण एव पश्यन्ति स्म। सुप्रसिद्धः जैनमुनिः ऋषभनाथ तीर्थङ्करः एतन्नगरस्थः एव आसीत्। तोषाल्याः प्रजाः नगरस्य मध्यभागे
तस्य महतीं शिलामूर्तिं प्रतिष्ठापितवत्यः आसन्। तां मूर्तिं सर्वे जनाः मतभेदेन विना परमया श्रद्धया पूजयन्ति स्म। मौर्यवंशस्थेभ्यः पूर्वं मगधदेशे शासनं कृतवान् कश्चित् राजा तां मूर्तिं पाटलीपुत्रं प्रति बलात् नीतवान् आसीत्। अतः कलिङ्गस्य राजा द्वित्रवारं पाटलीपुत्रस्य उपरि आक्रमणं कृत्वा तां मूर्तिं प्रत्यानेतुं प्रयत्नं कृतवान्, किन्तु सः सफलः न अभवत्। तदा जैनाः राज्ञः सान्त्वनं कृत्वा सहनायां क्षमायां च वयं सर्वेषाम् आदर्शाः स्मः। ऋषभनाथ तीर्थङ्करस्य मूर्तिः पाटलीपुत्रस्य शोभां वर्धयति इत्यत्र संशयः एव नास्ति। ऋषभनाथवर्ये अस्माकं भक्तिः न तु मूर्तिमात्रे, अतः सा मूर्तिः तत्रैव भवतु नाम। वयं तीर्थङ्करस्य अन्यां रमणीयां मूर्तिं निर्माय अत्र प्रतिष्ठापयेम चेत् वरम् इति उक्तवन्तः। एवं मूर्तेः प्रतिष्ठापनस्य प्रयत्नः यदा प्रचलन् आसीत् तदा एव अन्तिमस्य कलिङ्गराज्यस्य मरणम् अभवत्। राज्ञः मरणस्य अनन्तरं राज्यस्य शान्तेः भद्रतायाः च रक्षणे वाणिज्यस्य अभिवर्धने च निरताः सन्तः सर्वे मण्डलाधिकारिणः राज्यस्य सम्पदः वर्धने एव निरताः अभवन्। तदा अकस्मात् एकस्मिन् दिने गूढचराः वार्ताम् आनीतवन्तः यत् कलिङ्गस्य सीमाप्रदेशेषु मगधस्य सैनिकाः अधिकसंख्यया मिलन्तः सन्ति इति। तां वार्तां श्रुत्वा मण्डलाधिकारिणाम् आश्चर्यम् अभवत्। मगधस्य सेना अन्यत्र गमनाय अत्र आगता अस्ति उत अत्रैव आगन्तव्यम् इति उद्देशेन आगता अस्ति इति विषये गम्भीरतया चिन्तनम् आरब्धवन्तः ते मण्डलाधिकारिणः। तावती काले कूलङ्कषा नदी इव मगधसेना कलिङ्गराज्यं प्रविष्टवती एव। मगधसैनिकाः महता वेगेन अग्रे आगताः, निरपराधिनीः प्रजाः मारयन्तः स्वस्य मार्गे विद्यमानानि सर्वाणि गृहाणि अग्निना ज्वालयन्तः राजधानीं तोषालीं प्रति प्रस्थितवन्तः ते। एतां वार्तां ज्ञात्वा अनीतिकरम् इदम् आक्रमणम् अस्माभिः सम्मुखीकरणीयम् एव। मगधसेना अस्माभिः कथञ्चित् प्रतिप्रेषणीया एव इति उक्तवान् कश्चित् वृद्धः नायकः। शिष्टाः सर्वे अपि अधिकारिणः एककण्ठेन तस्य वचनम् अङ्गीकृतवन्तः। अतः सर्वे अधिकारिणः अनुक्षणं स्वस्य मण्डलानि गत्वा मगधानां दुराक्रमणं निरुध्य तेषां प्रतिप्रेषणाय सिद्धताः आरब्धवन्तः। एतस्य दुराक्रमणस्य सम्मुखीकरणाय प्रत्येकस्मात् गृहात् एकेन वा आगन्तव्यम्। तदर्थं परेद्यवि एव तोषालीं प्रति आगन्तव्यम् इति सर्वेषु ग्रामेषु नगरे च दूतानां द्वारा सडिण्डिमघोषम् उद्घोषणं कारितवन्तः ते। तत् उद्घोषणं श्रुत्वा यद्यपि जनाः आदौ भीताः, तथापि देशभक्त्यै स्वामिनिष्ठायै च प्रसिद्धाः ते स्वगृहेषु विद्यमानानि विविधानि आयुधानि गृहीत्वा तोषालीं प्रति प्रस्थितवन्तः। तोषालीनगरं यदा शत्रूणां वशं भवेत् तर्हि समग्रः देशः एव शत्रुवशः भविष्यति। अतः कथमपि राजधानी रक्षणीया इति सङ्कल्प्य बालाः, तरुणाः, वृद्धाः इत्यादयः सर्वेपि वयोभेदेन विना गणरूपेण राजधानीं प्रति आगताः। प्रशान्तेभ्यः ग्रामेभ्यः सर्वे पुरुषाः युद्धार्थं प्रस्थितवन्तः आसन् खलु। अतः ग्रामस्थाः महिलाः दुःखेन भयेन च रोदनम् आरब्धवत्यः। शत्रूणां सम्मुखीकरणाय राजधान्यां सम्मिलितानां जनानां कृते युद्धविद्यायाः पाठनं, योग्यं शिक्षणं च आरब्धम्।
तथैव सैन्ये स्थितानां सैनिकानां विशेषप्रशिक्षणम् अपि आरब्धम् अनुवर्तते।